प्रिय प्रेक्षकाः नमस्ते। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 45तमः श्लोकः अहमत्र पठामि। त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान्। अथ श्लोकस्य अस्य पदच्छेदः। त्रैगुण्यविषयाः वेदाः निस्त्रैगुण्यः भव अर्जुन निर्द्वन्द्वः नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान्। अथ श्लोकस्य अस्य अन्वयः। हे अर्जुन, वेदाः त्रैगुण्यविषयाः निस्त्रैगुण्यः भव निर्द्वन्द्वः नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान् भव। अथ श्लोकस्य अस्य सारांशः। भो अर्जुन, वेदाः सत्त्वरजस्तमोगुणसम्बन्धिनः एव। त्वं त्रिगुणेष्वतीतं नित्यसत्त्वे स्थितः योगक्षेमः अगणयन् आत्मनिष्ठश्च भव। धन्यवादः।